नमस्ते। श्रीगुरुभ्यो नमः। ॐ गणानां त्वा गणपतिकुं हवामहे कविं कवीनामुपमस्तवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणानस्त आनष्टन्म नोदवसीदसादनम्। ॐ श्रीमहागणाधिपतये नमः। ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ विश्वानि देव सवितर्दुरितानि परासुव यद्भद्रं तन्न आसुव। ॐ हिरण्यगर्भः समवर्तताग्रभूतस्य जातः पतिरेक आसीत्। सदाधार पृथिवीं द्यामुते मां कस्मै देवाय हविषा आविधेम। ॐ य आत्मता बलदायस्य विश्वमुपासते प्रशिषं यस्य देवाः यस्य छाया अमृतं यस्य मृत्यु कस्मै देवाय हविषा आविधेम। ॐ यः प्राणतो निमिषतो महित्वैक इत्राजा जगतो बभूव य ईशे अस्य द्विपतश्चतुष्पतः कस्मै देवाय हविषा विधेम। येन द्यौरुग्रा पृथिवी च दृढा येन स्पष्टभितं येन नाकः यो अन्तरिक्षे रजसो विमानः कस्मै देवाय हविषा विधेम। ॐ प्रजापतेन त्वदेतां न्यन्यो विश्वा जातानि परिता बभूव यत्कामास्ते जुहुमस्तन्नो अस्तु वयम् इष्याम पतयोरयीणाम्। ॐ स नोर्बन्धुर्जनिता स विधाता धामानि वेद भुवनानि विश्वा यत्र देवा अमृतमानश्यानाश्रितिये धामन्नद्यैर्ययन्त। ॐ अग्नेनय सुपताराये अस्मान् विश्वानि देववयुनानि विद्वान् युयोज्यस्मज्जुहुरानमेनो भूयिष्ठां ते नम वक्तं विधेम। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनां मृत्योर्मुक्षीयमामृतात्। ॐ द्यौ शान्तिः अन्तरिक्षं शान्तिः पृथिवी शान्तिः आपः शान्तिः ओषधयः शान्तिः वनस्पतयः शान्तिः विश्वे देवा शान्तिः ब्रह्मा शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि। ॐ भूर्भुवस्वः अग्न आयुंषि पवस आसुव जमिषं च नः आरबाधस्वदुच्छुनां स्वाहा। इदमग्नये पवमानाय इदं न मम। ॐ भूर्भुवस्वः अग्नरच पवमानः पाञ्चजन्यः पुरोहितः समीमहे महागयं स्वाहा। इदमग्नये पवमानाय इदं न मम। ॐ भूर्भुवस्वः अग्ने पवस्वस्वप अस्मे वर्चस्सुवीर्यं ददद्रयिमयि पोषं स्वाहा। इदमग्नये पवमानाय इदं न मम। ॐ त्वं नो अग्ने वरुणस्य विद्वान् देवस्य हृदो अवयाशिशिष्टाः यजिष्ठो वह्नितमस्सोषुचानो विश्वाद्वेषांसि प्रममुग्ध्यस्मत् स्वाहा। इदमग्निवरुणाभ्यामिदं न मम। ॐ सत्वं नो अग्ने अवमो भवति नेदिष्टो अस्या उषसव्यष्टौ अवयक्षणो वरुणं रराणो वेहम्रडेकं सुहवो न येदि स्वाहा। इदमग्निवरुणाभ्यामिदं न मम। ॐ इमं मे वरुणाशुलिहवमद्या च मृदय त्वामवस्युराचके स्वाहा। इदं वरुणाय इदं न मम। ॐ तत्त्वायामि ब्रह्मणा वन्दमानस्तदा शास्त्रे यजमानो हविर्भिः अहेडमानो वरुणेह बोध्युरुष्टं शमान आयुप्रमोषि स्वाहा। इदं वरुणाय इदं न मम। ॐ एते शतं वरुणये सहस्रं यज्ञिया पाशा विदता महान्तः तेभिर्नो अद्य सवितोत विष्णुर्विश्वे मुञ्चन्तु मरुतः स्वर्गा स्वाहा। इदं वरुणाय सवित्रे विष्णवे विश्वेभ्यो देवेभ्यो मरुद्भ्यः स्वर्गेभ्यः इदं न मम। ॐ अयाष्टाङ्गे अस्य नभिषष्टिपाश सत्यमित्र मया असि अयानो यज्ञं वहस्य यानो देहि भेषजं स्वाहा। इदमग्नये अयसे इदं न मम। ॐ उदुत्तमं वरुणपाष्णस्पद्दवादमं वे मध्यमं शताय अता वयमादित्यवृते तवानागजो अदितये स्याम स्वाहा। इदं वरुणाय आदित्याय अदितये च इदं न मम। ॐ भवतन समनसौ सचेतसावरे पशौ मा यज्ञं हिंसिष्टं मा यज्ञपतिं जातवेदसौ शिवौ भवतमद्यान स्वाहा। इदं जातवेदोभ्यामिदं न मम। ॐ नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ सङ्गच्छत्वं संवदत्वं संवमनांसि जानतां देवा भागं यथा पूर्वे संजनाना उपासते। ॐ समानी व आकूटि समाना हृदयानि वः समानमस्तु वो मनो यथा वशुषः सति। ॐ समानो मन्त्रः समिति समानी समानं मनसः चित्तमेषां समानं मन्त्रम् अभिमन्त्रे एव समानेन वो हविषा आजुहोमि। ॐ सं समिद्दिवसे वृषन्नग्ने विश्वा आनर्य इदस्पते समद्यसे सनो वशुन्याबर। ॐ तेजोसि तेजो मयि देयि वीर्यमसि वीर्यं मयि देयि बलमसि बलं मयि देयि ओजोसि ओजो मयि देहि मन्यमसि मन्यं मयि देयि सहोसि सहो मयि देहि। ॐ यां मेधां देवगणः पितरश्चोपासते तया मामद्य मेधया अग्ने मेधाविनं गुरु स्वाहा। ॐ अभयं मित्रादभयम् अमित्राद् अभयं ज्ञातादभयं परोक्षात् अभयं नक्तम् अभयं दिवानः सर्व आशा मम मित्रं भवन्तु। हरिः ओम्।